ॐ श्री गणपति अथर्वश्रश ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धरितासि त्वमेव केवलं हरितासि त्वमेव सर्वं खलु ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचा नमो शिष्यम् अवपश्चात्तात् अवपूरस्तात् अवोत्तरातात् अव दक्षिणातात् अवचोर्ध्वातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मया त्वम् आनन्दमयस्त्वं ब्रह्ममया त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं ततो जायते सर्वं जगदं त्वतिस्तिष्ठति सर्वं जगदं त्वैलेमेष्यति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारौ स्तुतौ सुनित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुः स्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा स्वं ब्रह्मार्भोसरोम गणादिपूर्वमुच्चार्य वर्णादितदनन्तरम् अनुस्वारपरतरः अर्धेन्दुलसीतं तारेणरुद्धम् एततौ मणुस्वरूपं गगारा पूर्वरूपम् अकारौ मध्यमरूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता सन्धिः सहिषा गणेशविद्या गणकरुषि निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपते नमः ओमेकदन्ताय मेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् ओमेकदन्तं चतुर्हस्तं पाष्ममुकुशधारिणम् रदं चं वर्ध्यस्य बिर्भरणं मूषकध्वजं रक्तलम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धाणुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्ताणुकम्पिनं देवं जगत्कारणमच्युतम् अविर्भूतौ च सृष्टदौ प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपते नमा प्रथमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतत् अथर्वशीर्षाय योधिते स ब्रह्मभूयाय कल्पते स सर्वता सुखमेधते स सर्वघ्नबाध्यते स पञ्चमहापापान् नृच्यते सायमधियाणौ दिवसकृतं पापं नाशयति प्रातृधियाणौ रात्रिकृतं पापं नाशयति सायं प्राहता प्रयुञ्जाणौ अपापो भवति सर्वत्राधीयाणौ पविघ्नौ भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्विशिषाय न देयं यो यदि मोहाध्यासति स पापयान् भवति सहस्रावर्तनात् यं यं कामतिथेतं तमणेन साधयेत अनेन गणपतिभिवंशति स वाग्मीभवति चतुर्थ्यामशपति स विद्यावान् भवति इतत् अथर्णवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो ध्रुवा कुरचति स वैश्रणोपमो भवति यो लाज्जर्जति स यशोवान् भवति स मेधावाण् भवति यो मोदकसहस्रं यजति स वाचितां फलं प्राप्नोति यः साज्यसिमितिर्यचति स सा सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान्यसाम्यग्रहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासनिधं वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नान् नृच्यते महादोषान् नृच्यते महापापान् नृचते स भवति स भवति य एवं वेदेत्युपनिषद् ॐ सहणावतु सह न उभुनक्तु सवीर्यं करवावहे वहे तेजस्विनावधि मा विद्विषां वहे ॐ भद्रं कर्णेभिः शृणुयाम देवः भद्रं पश्यमक्षिभिरचत्रः स्त्रिरैः अङ्गे स्तुष्ट वासन्ति देवहितं यदायुः स्वसि न इन्द्रो रुधश्रवाः स्वसि न पूषा विश्ववेदाः स्वसि न स्ताक्षो अरिष्टेमि स्वसि न ब्रूहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः शान्ति। ಇತಿ ಗಣಪತಿ ಅಥರ್ವಶ್ರಿಷ್ಯ ಸಮಾಪ್ತಮ ಗಣಪತಿ ಬಾಪ್ಪಾ.